विष्णु सर्वलोकमेश्वरं लोकाध्यक्षं स्वयं सर्वसुखादिभोगे सर्वज्ञं सर्वधर्मज्ञं लोकानां लोकनाथं मनस्वीतं सर्वभूतमोहनं ईशमे सर्वधर्माणां धर्मो निरतं मुदः एकत्यापुण्डरीकाक्षं कवयच्चन्द्रस्वदा परमयो महत्तेयं परमयो महत्तमः परमयो महत्तमः परमयपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वयप्पिता यतः सर्वाणि भूतानि भवन्त्यादिगामिनि यस्मिश्च प्रलयं यान्ति पुनरेवैवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि मौनानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो